यो वेदां ब्रह्मणा तस्मै ब्रह्मज ब्रह्मण आयत्यं प्रजाम्बरो भागवेन ब्रह्मणये ब्राह्मणार्थे उद्धरे ब्राह्मणाय सर्वा देवता सर्वाधिदेवैनो देवताभिरुद्धरति ब्राह्मणे वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्ना श्रीरङ्गे एता देवता प्रीणाति पर्याप्त्या अनन्तराय सर्वस्तोमोदरात्रमुत्तममहद्भवति सर्वस्याप्त्यै सर्वस्य नित्यै सर्वमेव तेन सर्वज्ञयते शतञ्जेव शरणो वर्धमानयच्च विदगणो भवति शतमिति शतं दीर्घमायुर्वर्धयेनावर्धयन्ति शतमेवमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुत्ताग्ने हविषादिशाना घृतप्रदेका घृतयाने
सत्यासंदु संदु सत्या सत्यासंदु यजमानस्य यजमानस्य संदु सत्यासंदु यजमानस्य संदु यजमानस्य यजमानस्य संदु यजमानस्य कामा यजमानस्य संदु यजमानस्य कामा यजमानस्य कामा